या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु मां स्कन्धमातारूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु
मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु मां स्कन्दे मातारूपेण